श्रीमात्रे नमः। ओम श्री गुरुभ्यो नमः। श्री मूक पंचशती आर्या शतकम 21 to 30 श्लोकास। पुरतः कथानुकरवै पुरवैरि विमर्द पुलकितांगलतां पुनतीं काञ्जीदेशं पुष्पायुधवीर्य सरस परिपाटीं पुण्या कापि पुरन्द्री पुङ्कितकन्दर्भ सम्पदा वपुषां पुलिनचरी कम्पायाः पुरमदनं पुलकनिचुलितं कुरुते तनिमाद्वैतवलग्नं तरुणारुणसम्प्रदाय तनुलेकं तडसीन्नीकम्पायास्तरुणिम सर्वस्वम् आद्यमद्राक्षं पौष्टिककर्मविपाकं पौष्पशरं सवितसीम्निकम्पायाः अद्राक्षम् आत्तयौवनम् अभ्युदयं कञ्जिदर्दशशिमौलेः संश्रितकाञ्जीदेशे सरसिजदौर्भाग्यजाग्रतुत्तंसे संविन्मये विलीये सारस्वतपुरुषकारसाम्राज्ये मोदितमधुकरविशिखं स्वादिमसमुदायसारकोदण्डम् आदृतकाञ्जीकेलनम् आदिमम् आरुण्यभेदमाकलये उररीकृतकाञ्जीपुरीम् उपनिषदरविन्दकुहरमधुधाराम् उन्नम्रस्तनकलशीम् उत्सवलहरीम् उपास्महे शम्भोः। येन शिशुदीर्घलोचनं येन परिपन्ति सन्ततं भजताम् एकाम्रनाथजीवितम् एवं पददूरमेकमवलम्बे स्मयमानमुखं काञ्जीम् अयमानं कमपि देवताभेदं दयमानं वीक्ष्य मुहुः वयमानन्द अमृताम्बुधौ मग्नाः कुतुकजुषी काञ्जीदेशे कुमुदतपोराशिभागशेखरिते कुरुते मनोविहारं कुलगिरिपरिबृढकुलैकमणिदीपे। श्रीमात्रे नमः।